राष्ट्रवादस्य विषयः स्यात्, संस्कृतेः विषयः स्यात्, सामाजिकः विषयः स्यात्, विज्ञानस्य विषयः स्यात्, यः कश्चिदपि विषयः भवति मानवानां मानवेषु सर्वेषां ये केचिदपि समाजे स्युः सर्वेषां प्राणिनां परिष्काराय समृद्ध्यै सर्वमेव सर्व एव सिद्धान्तास्तत्र तत्र निहिताः वर्तन्ते। अवलोकयन्तु संस्कृत भाषा अस्माकं चेतना अस्ति, चेतना यतो हि भाषा चेतना भवति, न केवलं बाह्या ये विचारा भवन्ति तेषां प्रकाशनाय भाषा भवति, अपि तु अहं ब्रह्मास्मि इत्येवं रूपेण यत् ज्ञानमस्ति या चेतना वर्तते, ये वयम् स्मः वयं के इति सर्वं तत्र भाषा माध्यमेन अस्माभिः ज्ञायते। कश्चिदपि प्रत्ययः न भवति विश्वस्मिन् यः भाषां विहाय सम्भवेत्। आजादस्य विषये भवन्तः सर्व एव जानन्ति, स्वातन्त्र्यान्दोलनस्य उन्नायकाः अथ च संस्कृते एव यः कश्चित् छात्रः अस्ति सः आत्मनः बलिदानाय समुत्सुकः भवेत् इति आजादपक्षतः अस्माभिः ज्ञेयं भवति।